श्रीमद् वाग्भटविरचितम् अष्टाङ्गहृदयं सूत्रस्थानं रोगानुत्पादनीयम् अध्यायः श्लोकः विसर्पकोटकुष्ठाक्षी कण्डूपाण्ड्वामयज्वराः सकाशश्वासहृल्लास व्यङ्गश्वयतवो वमेः। समासः विसर्पकोटकुष्ठाक्षी कण्डूपाण्ड्वामयज्वराः। विसर्पः च कोटः च कुष्ठः च अक्षिकण्डुपाण्ड्वामयाः च ज्वरः च। द्वन्द्वसमासः अक्षिकण्डुपाण्ड्वामयाः अक्षिणी च कण्डुः च पाण्डुः च तेषाम् आमयाः कासश्वासहृल्लास व्यङ्गश्वयतवः। कासः च श्वासः च हृल्लासः च व्यङ्गः च श्वयतुः च। द्वन्द्वसमासः सन्धिः सकासश्वासहृल्लास व्यङ्गश्वयतवः प्लस वमेः विसर्गसन्धि हषि च। सन्धिः इन्सैड् समासः कुष्ठ प्लस अक्षि कुष्ठाक्षि सवर्णदीर्घसन्धि अकः सवर्णे दीर्घः। पाण्ड्वामय पाण्डु प्लस आमय यणुसन्धि इको यणचि। हृल्लास हृद् प्लस लासः परसवर्णसन्धि तोर्लि। अन्तलिङ्गविभक्तिवचनानि विसर्पः अकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं कोटः अकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं कुष्ठः अकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं अक्षि इकारान्तनपुंसकलिङ्गप्रथमाविभक्ति एकवचनं कण्डुः उकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं पाण्डुः उकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं आमयः अकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं ज्वरः अकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं कासः अकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं श्वासः अकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं हृल्लासः अकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं व्यङ्गः अकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं श्वयतुः उकारान्तपुल्लिङ्गप्रथमाविभक्ति एकवचनं वमेः इकारान्तपुल्लिङ्गषष्ठीविभक्ति एकवचनं। पदार्थः विसर्पः सेल्युलिटिस् कोटः अर्टिकेरिया कुष्ठः स्किन् डिसीसेस् अक्षि डिसीसेस् ऑफ ऐस् कण्डुः इचिङ्ग् डिसीसेस् पाण्डुः अनीमिक् डिसीसेस् आमयः डिसीस् ज्वरः फीवर् कासः काफ् श्वासः ब्रीदिङ्ग् डिसार्डर् हृल्लासः हार्ट् डिसीसेस् व्यङ्गः हैपर्पिग्मेण्टेशन् ऑफ फेस् श्वयतुः एडिमा वमेः ऑफ वामिटिङ्ग्। अन्वयः वमेः विधारितायाः विसर्पकोटकुष्ठाक्षि कण्डुपाण्ड्वामयज्वराः सकासश्वासहृल्लास व्यङ्गश्वयतवः च स्युः। अर्थः vomiting reflex when held causes visarpa cellulitis kota urticaria kushta skin diseases akshiroha diseases of eyes kandu itching panduroha anemia jwara fever kasa cough shwasa asthma hrillasa acidity vyanga hyperpigmentation of face and swayatu edema। धन्यवादः।